Hari Om everyone. Hari Om. Hari Om everyone. Hari Om Lakshmi. How are you? I'm trying to see who all, we are going to start right again from beginning, I think. Isn't it? That's what Lakshmi has put. Oh, okay. Last week, I didn't join on Tuesday, so I'm not sure what you all did. So let's start from beginning today. Okay, even I didn't join on Tuesday. Whoever chants, so whoever comes first. So the first is Anika, Arjun and Anish. They are not here. Shamila is there, but I don't know if she's joining. Nikhila is also there. Oh, there's a call coming up. Hari Om Lalita, how are you? You're muted. What happens to this song? Okay. Okay, good. Good to see you. So nice and all immersed in Narayaniam things. Yeah, actually, all the others I have left. I don't chant Devi things. I don't do this. Only Narayaniam. Only Narayaniam. Okay, I'll tell you what. Male, wait. Male Vanakkam. Vilas is talking. Oh, Male Vanakkam. In our house, there is only one noise, one sound now. Yes. Or chanting. Narayaniam chanting. I keep on chanting. It is yes. So okay. Nice. It's so nice. Why, we'll do one thing. Why don't we chant the Dhyana Shloka? Who is willing to chant? Put your hand up. Not me. I just was scratching. So who is ready to chant the Dhyana Shloka? Okay, Indraji, very good. So who we'll also... doing? Huh? Who is doing Dhyana Shloka? Indraji. Okay, okay. And then after that, what we do now is we'll try and follow the order. So basically, okay, looks like it. I am going to be the first because I'm doing 25. Oh, no, before that, Indraji is there. You're doing 24. 22nd, yeah. Who's doing 22nd? 22. Oh, that's you. Is it Lalita? Okay. Okay, you do it. Then 22, 24, 25. Then Chitra ji, two of them. Then again, it's me, unless Pushpa joins in between. Lakshmi Vempati is also there. Okay, we'll follow this order. If anybody comes in between, they can go back and chant, I think. Yeah, otherwise, not possible. So, Indraji, you want to chant the Dhyana Shloka? Lataji, may I recommend something? After 5 to 10 minutes of class, if somebody joins, I would recommend not going back. Just keep continuing the flow. Yeah, okay. Yeah, that is right, yeah. Right. That is true. Yeah, just continue. Yeah, okay. But if there are not many people, then we can go back. Correct, correct. Yes, once like everybody is done and you still have half an hour, for example, and then they join, you know. Yeah, okay. Yeah, sure. Sounds okay. Okay, thank you. But I thought Thank we'll you for also do leading. Dhyana Shloka. Yes, we're starting with Dhyana Shloka, yes. Yeah, so Indira ji volunteered. I said somebody Perfect. can, you know, yeah. Okay. Very good. Thank you, Lata, for taking care of this. I won't be able to be full time, okay? I'll just listen. No problem. Okay. Om Shri Ganeshaya Namaha Shriman Narayaniyam Dhyanam Om Shri Gurubhyo Namaha Ajanana Padmarkam Gajanana Maharnisham Anekadantam Bhaktanam Ekadantam Upasmahe Shri Mahaganapataye Namaha. Sorry to stop you. Can you start the first line again? Or just read the letters? Maybe something in your book. Lakshmi, do you want me to stop and correct? Only for Dhyana Shloka for Indiraji for sure. Okay. Okay. Because her English and what we are saying might be a little different, and I don't want her to have the wrong. Okay. Yeah, thank you. Agajanana Padmarkam Gajanana Maharnisham Anekadantam Bhaktanam Ekadantam Upasmahe. It is Bhaktanam, Bhaktanam, Mahaprana. Anekadantam Bhaktanam Ekadantam Upasmahe Shri Mahaganapataye Namaha. Can I go to the next? Yeah. Gurave Sarva Lokana Bhishaje Bhavaroginam Nidhaye Sarva Vidyanam Dakshinamurtaye Namaha Asmad Guru Charanaravinda Namaha Jnananandamayam Devan Nirmalam Sphatikakritim Adharam Sarva Vidyanam Hayagrivam Upasmahe Shri Hayagriva Murtaye Namaha. Okay, Indraji, well done. Only thing, when you say Devam, you pause, then you say Nirmalan, but Devan, you can't pause. Okay, okay. Because it is Devam. But if you are not, don't want to pause, you can say Devan Nirmalam Sphatika Kritim. Okay, that Anuswara rule has to be followed. Yeah. Okay, next. Saraswati Namastubhyam Varade Kamarupini Vidyarambham Karishyami Siddhir Bhavatu Me Sada Shri Mahasaraswatyai Namaha. Vidya, no, it's Vidya. Vidyarambham Karishyami. I made it Mahaprana. No, you didn't. No. Sorry. Vidyarambham. That sound has to come. Vidya Rambam Bam. No, okay. If you say Rambam, then you have to pause a bit because we are continuing. Oh. Vidya Rambam Karishyami. You get it? Vidya Ramban Karishyami. Bha Mahaprana. Vidya Rambhan Karishyami. Siddhir Bhavatu Me Sada. Shri Mahasaraswatyai Namaha Uma Komala Hastabja Sambhavita Lalatakam Hiranya Kundalam Vande Kumaram Pushkarasrajam Vetrivel Muruganak Hara Haro Hara. Okay, Hiranya Kundalam Vande. Oh no, because Tanuswara before the Va. Letter Va. Thanks, I have not marked all this. So, Hiranya Kundalam Vande Kumaram Pushkarasrajam. Let's not do the Anuswara correction today. Okay, only if there are any no blatant, because I think she hasn't marked it. If you don't mind, only because of others' times, right? I know the only blatantly I would see is if she has any anything in English that we find, Mahaprana missing or English letters that are wrong. Okay, fine. That she's chanting. I won't look into Thank that. you. Okay, fine. Yeah. Thank you. Okay, go to the next. Bhutanatha. Yeah. Bhutanatha Sadananda Sarva. Bhutanatha. The first is Alpa Prana. Bhutanatha Sadananda Sarva Bhuta Daya Para Raksha Raksha Mahabaho Shastre Tubhyan Namo Namaha Swamiye Sharanam Ayyappa Komalan Kujanam Venum Shamalo Yang Kumarakaha Veda Vedyam Param Brahma Bhasatham Purato Mama. Bhasatha is Alpa Prana, okay? No, it's okay. Don't repeat it. You just mark it there. Let's go on to the next. Sayankale vanante kusumita samaye saikate chandrikaya trailokya karshanangam suravara mohana pangamurtim sevyam shringara bhavaihi navarasa bharitaihi bharitaihi navarasa bharitaihi navarasa Bharitaihi Gopakanya Sahasraihi Vandeham Rasakeli Ratamati Subhagam Pushya Gopala Pashya Gopala Krishnam. Okay, it is Ratamati Shubhagam, not Su. The original print did say Su, it is Shu. Shu is it? Okay, it's marked. Yeah, I know we made changes, that's why. Okay, Anila, that go to that. Anilash Kesham Jwalita Makarasa Kundalam Mandahasa Sandadram Kaustubha Shri Parigatavanama Loruha Rabhiramam Shri Vatsangam Subahum Mridula Saduratam Kancha Kanchana. Can you repeat that? Mridula Sadudaram. Okay. Mridula Sadudaram Kanchana Chaya Chelam Charushnigdhoru Mambhoruha Lalitapadam Bhavayeham Bhavantam Shri Krishna Govinda Hare Murare He Natha Narayana Vasudeva Shri Krishna Govinda Hare Murare He Natha Narayana Vasudeva Shri Krishna Govinda Hare Murare He Natha Narayana Vasudeva Sada Sarvatra Govinda Nama Sankirtanam Govinda Govinda Mokshabdhisara Mayada Bhagavatakya Dadno Dadno Narayaniya Navanita Maho Gruhitva Maya Mayogha Paritapta Janaya Yogat Narayana Avanisuraya Manostu Tasmai Namostu Tasmai Namostu Tasmai Ganga Gita Cha Gayatriya Picha. No, Gayatriya Picha. Gayatriya Picha. Triya Picha. No, you have to join the two words. Okay, never mind. I wrong. Ganga Gita Cha Gayatriya Picha Tulasika Gopika Chandananta Salagrama Bhipuja Parapurusha Tathai Kadashi Namavarnaha Etanyashtapya Yatnan Yapikala Tvat Prasada Pravardhya Shipram Mukti Pradani Tyabhidadau Rishayasteshu Mau Saja Ethaha. Yeah. Indraji, later I will send you the correction. Yeah. Now we won't go through this. Yes. Go to the next. Haraye Namaha. Gopika Jeevana Smaranam Govinda Govinda Shri Ponnu Guruvayurappane Sharanam Ananda Chinmayane Sharanam Chota Nikkara Bhagavati Ammaye Sharanam Narayana Akhila Guru Bhagavan Namaste. Okay, well done. So is it going to be, who's going to chant first? Anika, are you good to see you today? Anika, 1, 2, 3, 4, 5. So you're going to chant all 5? Okay, start. Sandranandavabodhatmakamанupamitam कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा भजति भत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतेन्द्रियैस्ते वपुरिति बहु श्रूयते व्यासवाक्यं तत्स्वच्छत्वाद्यदच्छादिति दितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषपूर्णे निर्लीनानेकमुक्ता मुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोल्लोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कला स्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्या तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तन्मातिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमा विभवाकुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं लावण्यस्यैकसारं सुहृते जनदशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सं चिन्तकानां वपुरनुकलये मारुतागा प्रनाथ कष्टाते सृष्टिचेष्टा बहुतरभवच्छेदावहा जीवभाजामि मित्येवं पूर्वमालोचिदमजितमया नैव मद्याभिजाने। Anika, one second. The first line, did you end it in Jiva Bhaja or Jiva Bhajam? Jiva Bhaja. Don't end, because if you say Jiva Bhajan, no, you have to, if you want, you can, if you end it as Jiva Bhajam and then say Ittevam, it's better. That means there's a little pause there. Jiva Bhajam, then next line will be Ittevam Purvamalo. Okay? You repeat that line from beginning. कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजा इत्येवं पूर्वमालोचितमचितमया नैव मद्याभिजाने नो चेज्जीवा कथं वा मधुरतरमिदं स्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपुरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तै पुरस्तैरनभ्यर्थितानश्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी तु मम विलषति व्यर्थमर्थिव्रजोऽयं कारुण्यात् काममन्यन्ददति खलु परे स्वात्मदस्त्वं विशेषादैश्वर्याधीशते तेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्यास्त्वं चात्मा राम एवेत्यतुलघु नगणाधारशौरेर्नमस्ते। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणा तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलबद्ध विदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् प्रहर भगवच्छद्वमुख्या श्रेयोऽसि। Then we are ending like every dashakam, Narayana Akhila Guru Bhagavan Namaste, and then go to the next. So can you say that? Narayana Akhila Guru Bhagavan Namaste. Then Surya continue. Suryaspardhi किरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं तद्रूपं वनमाल्यहारपटलश्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कगतगदा शङ्खारिपङ्केरुहा काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी मालम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुकां चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयादचापलबलाच्चापल्यवा तोदभूत् लक्ष्मीस्तावकरामणीयकहृदैवेयं परेश। स्थिरेत्यस्मिन् तस्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनास्तेष्वेषा वसति स्थिरै वदयेत प्रस्तावदत्तादरा। एवं भूतमनोज्ञता नवसुधा निष्यन्धसन्दा सन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वता। सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चन्त्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगेश्वरै गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ। निष्कामन्नीतस्य धर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं फलं यदौपनिषद्ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराण्यनिकर्मपटलान्याचर्यनिर्यन्मला बोधे भक्तिपथे तवाप्युचितितामा आयान्तिका किं तावता। क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनश्चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु खता रसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती। सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे तत्त्वत्पद प्रेम प्रौढिरसार्द्रता द्रुततरं वातालयाधीश्वर। नारायण अखिल गुरु भगवन् नमस्ते। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः। चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममूनहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति भतजन बत विष्णो कुरु दया। भवत्पादाम्बोजस्मरणरसिको नाम निवहानहं गायं गायं कुहचन विवत्स्यामि विजने। कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृता मदीयक्लेशौघप्रशमनदशा नाम कियती। न के लोकेऽस्मिन् निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते। मुनिप्रौढारूढा जगति खलु गूढात्मक गतयो भवत्पादाम्भोजस्मरणवीर विरुजो नारदमुखा चरन्ति शस्वैरं सतत परिनिर्भात चरि परचित् सदानन्दाद्वैत प्रसर परिमग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये दशेषक्लेशौघन्न खलु हृदि सन्देह कणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचो भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधे बोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरं विधूत्यक्लेशान्मे कुरुचरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयं त्वद्रूपं परं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहु बहुहर्षाशुनिवहो यथा विस्मर्यासं दुरुपशमपि परिभवात् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगत भारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमना किमुक्तैर्भूयोभिस्तव हि करुणायावदुधियातहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लृप्ते पादे वरदनव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नितु नितिनुति निक्षेवा विरचयन्. Anika, this last two lines you practice later with your mom, okay? That one comes together, you cannot break it. So practice with your mom. Okay, then Narayana Akhila Guru and go on to the next. Narayana Akhila Guru Bhagavan Namaste. Kalyata mama Purushvatavati kalyate bhavadupasanayaya spashtamashtavidha pushtaya shutava tushtimapnuya brahmacharya dridhatadibhiryamaihi aplavadiniyamaischa bhavitaah kurmahe dridhamami sukhasanam pankajaatyamapi va bhavatparaah तारमन्तरनुचिन्त्य सन्ततं प्राणवायमभियम्य निर्मलाः इन्द्रियाणि विषया तथा परित्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेमधिशनामुहुर्मुहुः तेन भक्तिरसमन्तराधृतामुद्वयेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी उन्मिषन्मधुरता हृदात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनुरूपिणीं स्थितिं त्वत्समाधिविमद्। त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परीक्षिता वारभेमहि च नाम वारभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोलसत्त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलौषधाशयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महारालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवतु पाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथ वा वसन् प्राकृतप्रलय एति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलद्यो महाप्रकृतिसत्तकाकृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि मा नारायण अखिल गुरो भगवन् नमस्ते व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राप्राकृत प्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतालयं नो मृत्युश्च तदामृतं च समभून्नाह्नो न रात्रे स्थितिस्तत्रैकस्त्वमसि यथाखिल परानन्द प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलायति मेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च द्विपराधकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयं मायाता खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रिया मायासन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथमः भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्यौ द्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधका महत्तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोदबहुलं विष्णो भवत्प्रेरणा सोऽञ्च त्रिगुणक्रमात्त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसादिति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियं। देवानिन्द्रियमानिनो कृत दिशा वातार्कपाश्यश्विनो वह्नीन्द्राच्युतमित्र मित्रकान् विधु श्रीरुद्रशा शारीरकान् भूमन्मानसबुद्ध्यहङ्कृत कृतिमिलच्छित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वां च एवासृज जातस्तैजसतो दशेन्द्रियगणस्तत्तामसां शात् पुनस्तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद् व्योम ततः समर्चित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोत्तचरसं तोयं च गन्धं मयि। एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्। एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथङ् नोषेकु भुवनान्तं निर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्त्वत्त्वान्यमुन्या विषंश्चेष्टा शक्तिमुदीर्यता निघटयन् हैरण्यमण्डं व्यधाः। अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगत् रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमात्रायस्व सर्वा मया। नारायण अखिल गुरो भगवन् नमस्ते। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिर्वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते। तद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाः शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवा भुजास्तनयुगन्तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः। श्रोणीस्थलं मृगगणः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनं वदनाब्ज बाहुच्चारु चारुरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगा नारायण अखिलगुरो भगवन्नमस्ते। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनस्तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नासि नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणी मे नमः शिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणां कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्त तपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीप्यन्ति दिव्या जनास्तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत्। नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैक कुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवं तत्ते पदं देहि मे। तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणं विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो भातु मे। कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननं राजत्कम्बुगदारि पङ्कज धर श्रीमद्भुजामण्डलं स्रष्टुष्टुस्तिकरं वपुस्तव विभो मद्रोगमुद्वासयेत्। दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषतं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतं त्वां भजे। आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते। इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तौ समुदैरयः स भगवन्नुल्लासयोल्लाघता। एवं नारायण अखिल गुरो भगवन्नमस्ते। एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूतस्त्वत्त एवाप्य वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समौ स्वसृष्टैर्नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधन समास्ति तदापि सृष्टिः। पञ्चाशदब्दमधुना स्वययोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुस्तदेतमेकार्णवमास विश्वं तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वाङ्खिल विश्वनाथ विबुध्य च त्वं चलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीलान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् ततस्त्वदीयादयेनाभिरन्ध्राः उदञ्चितं नाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमालां माला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुहकुङ्मलन्ते कलेबरात्तोयपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो नारायण अखिलगुरो भगवन्नमस्ते। स्थितस्य कमलोद्भवस्तव हिनाभिपङ्केरुहे कुतस्विदिदमम्बुधाबुदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगाद्विकसदृष्टदृष्ट्यम्बुजा महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्। अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान्। ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्। निवृत्य कमलोदरे सुखनिषन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः। अदृष्टचरम् अद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमुकटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभङ्गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शितप्रचुरवैभवश्रीपदे हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः गुरुष्वद्धीयमाशु मे भुवननिर्मितौ कर्मठामिति द्रुहिणवर्णितस्वगुणबंहिमा पाहि मां। लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे तुदीर्य गिरमादधा मुदित चेतसं वेधसम्। शतं कृत तपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान्। तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथा विध कृपाभरो गुरुमारुत्पुराधीश्वर त्वमाशु पाहि मां गुरुदयोक्षितैः ईक्षितैः। नारायण अखिल गुरो भगवन्नमस्ते। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्नूनि भूरहयमा। भूरहमयानि तथा तिरश्चान् जातिं मनुष्य निवहानपि देवभेदान् मिथ्याग्रहास्मि मतिराग विकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधांस सृष्ट्वा उद्दामतामसपदार्थविधान दूनस्तेन त्वदीय चरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सकनौ सनन्दं भूयः सनातनमुनिौ च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पादभक्तिरसिका जगृहुर्न वीणा वाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजा सृजत पश्चरमङ्गलायेत्याचष्टतं कमलभूर्भव दीरिमात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिस्तत्राङ्गिरा कृतमुनिः पुलः स्फुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाण्यौ विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैरुद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्ग वृद्धिमप्राप्नुवंस्तव पदाम्बजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकलानि विवर्धयस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् नारायण अखिल गुरो भगवन् नमस्ते. Who is next? Okay, 1 second, Arjun. You've done well, most of it. A couple of places, you know, they have to be chanted together, the two lines. So you look at the meaning and make sure that you're not breaking it wrong, okay? I didn't just look in the meaning and try to say it together a few places. Okay. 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 Next, Anish. Yeah. Oh, and one more thing. Did we chant 3 times that verse? Is it Asmin Paratman? Asmin Paratman has to be chanted 3 times. Remember that. I didn't hear Arjun chant that. Thank you. Yeah, he chanted only once. So, yeah. 3 times you must chant. Okay? Oh, okay. In the 8th Dashakam. Okay. क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनगादयस्ते भवद्दिलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदिक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तो भवदाश्रयौ तौ हरिस्मृतिर्नोस्थितिने मतुस्तान् तदेतताज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरांसार्पितचारुबाहुरानन्दयंस्तानभिराममूर्त्या प्रसादगीर्भिस्तुवतो स्तुवितो मुनीन्द्राननन्यनाथावथ पार्षदौ तौ सौरम्भयोगेन भवै सौरङ्गयोभेन भवैस्त्रिभिर्मामुपेतमित्यात्तकृपं तकृपन्यनगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यो हिरण्यपूर्वः कशिपः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान्निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय भावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचारगर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश सदा नारायण अखिलगुरो भगवन् नमस्ते स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं मरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूरम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत्। हा हा विभो जलमहन्यपिबं पुरस्तादद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी सदा सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द अङ्गुष्ठमात्रवपुरत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम् अग्रे तथाविधमुदीक्ष्य भवन्तमुच्चैर्विस्मेरतां विधिरगात् सहसूनुभिः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थं विचिन्तयति धारति शैलमात्रः सद्यो भवन्खिल जगर्तिति घोरघोरं तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्सोऽत्र हर्षूलमनाः परिणत्य भूयस्तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तबालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलतः परिघूर्णदक्षिणा स्तोत्रन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थानाकम्पयन् वसुमतीमगवेषयस्त्वं दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूट किटिर्विभोत्तम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधास्सलीलम् अभ्युद्धरन्नथ दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् नारायण अखिलगुरो भगवन्नमस्ते हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तौ सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दंस्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति देनाभिगदितः न दण्पासौ क्वासाविति स मुनिना दर्शितपथो भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन्। महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन मनसा स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्थामृधविधौ। गदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता। नरालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे। गदोन्मर्ते तस्मिंस्तव खलु गदायां दितिभुवः गदाघाताद् भूमौ झटिति पतितायामः भो। मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलचननं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे। ततः शूलं कालप्रतिमरुषिदैत्ये विसृजति त्वयिच्छिन्दत्येनत्करकलितचक्रप्रहरणात्। समारुष्टो मुष्ट्या स खलु विदुदंस्त्वां समतनोत् कलान्माये मायास्त्वयि किल जगन्मोहनकरी। भवज्जक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषां धमनसम्। गरिष्ठाभिर्मुष्टिप्रहितिभिरभिघ्रन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः। महाकायः सोऽयं तव चरणपातप्रमथितः गदगलद्रक्तो वक्त्रादपतदृशिभिश्लाघितहतिः। तदा त्वामुद्दामप्रमदभरविद्योतिहृदया मुनीन्द्रास्सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम्। क्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ स्त्रुगपि वदने चोदर इडा। गृहाजिह्वयान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदकलदेशेऽप्युपसदः। मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन्। स्वधिष्ण्यौ सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते। नारायण अखिल गुरो भगवन्नमस्ते। समनुस्मृति तावकाङ्घ्रियुग्मः समनुपङ्कज सम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखं निनाय। समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीय वाचा धृतसर्करसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे। गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय। सदा सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द। स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुष्यतरूपया महिष्य गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम्। मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादं। सा पुनस्तदुपासन प्रभावात् दयिता सपुनस्तदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् नारायण अखिल गुरो भगवन् नमस्ते। Excuse me, Anish, one sec. In the 9th verse, after you finish, you must chant Sada Sarvatra Govindanam. Oh, I'm sorry. Just make a note, okay? Yeah. Never mind. Continue with the next Dashaka, 15. Okay. Matiriha gunasakta bandhakristeshvasakta tvamritakrutu paran parundhe bhakti yogastu saktim महदनुगमलभ्या भक्तिरेवात्र सत्साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूतैन्यगाधीः प्रकृतिगणगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैर्मयि सुरसरिदोघप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्पन् प्रतिदिनमनुपुष्पन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयो लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी महिनिहितमकामं कर्म तु दत्कपार्थम् पदार्थम्. Repeat that. कर्मतूत्कपदार्थम्. No, tudak. No, what do you have there? Oh. Karma tudak pathartham. Karma tudak pathartham. मयि निहितमकामं कर्म तु दक्पतार्थं कपिलतनुरिति त्वं देवहूत्यै नगादीः इति सुविदित वेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्या परम किमुपहूक्त्या त्वद्वतां भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्री वदसि खलु दृढं त्वं त्वद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं नारायण अखिल गुरो भगवन् नमस्ते. Okay, well done. Shyamala ji is next. Okay. दक्षो विरिञ्च तनयोथ मनुस्तनुजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहा हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुशुभे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रवृषूर्नुनुवूसुरौघाः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द दैत्यों सहस्रकवचं कवचैः परीतं सहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मित तपःसमरौ भवन्तौ शिष्टैककङ्कटममून्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भातृमानबदरीकाश्रममध्यवात्सिः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिघाय मारं कामो वसंत मलयानिलबन्धुशाली कान्ता कटाक्ष विशिखैर्विकसाद्विलासैः विद्यन्मुहुर्मुहुर्कम्पमुदीक्ष च त्वां भीरुस्त्वयाथ जगदे मृदुहासभाजा भीत्या लमङ्गज वसंत सुराङ्गनावो मन्मासंत्विह मन्मानसंत्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तु स्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षिः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैकिल मोहमापुः दत्तान् त्वया च जुगृहुस्त्रपयैव सर्वस्वरवासि गर्वशमनीं पुनरूर्वशीं तां दृष्टवोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन्महिमावमर्षात् एवं प्रशान्तरमणीय तरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्धो नात्याधृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमुखस्स तु कृतशीर्षो देवो प्रसादितहराधतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश नारायणाखिलगुरु भगवन्नमस्ते। उत्तानपाद नृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगति शरणं गता भूत्। अङ्गे पितुस्तुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति सुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति तारवश्ये दूरं दुरुक्तिनिहितः स गतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणौ शिशवे शशंस। आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वत्त्वामारराध तपसा मधुकाननान्ते। ताते विषन्न हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान्। तावत्तपो बलनिरुच्छवसिते दिगन्ते देवार्थितस्तव मुदयत्करुणार्द्रचेताः त्वद्रूपचित्रसनिलीनमते पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः। त्वद्दर्शन प्रमद भारतरङ्गितन्तं दृग्भ्याननिमग्नमिव रूपरसायने ते तुष्टुष्माणमवगम्य कपोलदेशे तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण। तावद्विबोध विमलं प्रणुवन्तमेनं मा भाषथास्त्वम् अवगम्य तदीय भावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्योचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराजभारः यक्षेण देव निहते पुनरुक्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्यां शान्त्या प्रसन्न हृदया धनतादुपेतात् त्वद्भक्तिमेव सुदृढां वृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातो मात्रा समन् ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान्। ओम नमो भगवते वासुदेवाय। Om Okay, namo one second, Shyamala ji. This one, the verse 10, the last word, didn't you practice a bit more? Sudrudhama Vrinon Mahatma. Sudrudhama Vrinon Mahatma. Yeah, that dha is a Mahaprana, and some of the dvitvas also practice a bit more. Okay? Okay, then, yeah, end it please. I'm sorry, I stopped you. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Sada Sarvatra Govinda Nama Sankirtanam Govinda Govinda. It is only Narayana Akhila Guru. You don't say Sada Sarvatra. Okay. So after every dashakam, we say Narayana Akhila Guru Bhagavan Namaste. Okay? Okay. Yeah. Now go to the next. I didn't say that for this. Narayana Akhila Guru Bhagavan Namaste. Jatasya Dhruvakula eva Tunga Kirte Angasya Vyajani Sutassavena Nama यद्दोषव्यथितमतिः स राजवर्यस्त्वत्पादे निहितमनावनन् गतो भूत्। पापोऽपि शिथितलपालनाय वेनः पौराध्यैरूपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययैन्यरौतसीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरु कैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दोर्दण्डे परिमथिते त्वमाविरासिः। विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भाविभूरिवीर्यः वेनार्थ्या कबिलित सम्पदन्धरित्रीमाक्रान्तन् निजधनुषा समामकार्षिः भूयस्ता निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचित चारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दौ सुरभितनुं मधुदुहस्त्वम् आत्मानै यजति मुखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालु शतमख एत्य नीच वेषः हित्वा श्वन्तव तनयात् पराजितो भूत्। देवेन्द्रं मुहुरिति वाजिनौ हरन्तं वनौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तद्दत्त्वं वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्टा सनकमुखान् मुनीन् पुरस्तात् विज्ञानौ सनकमुखोदितं दधानः स्वात्मानौ स्वयमगमौ वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् नारायणाखिलगुरु भगवन्नमस्ते। पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीन बर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसुतान् अजीजनत्वत्करुणाङ्कुराने पितुः निरतस्य शासनाद् भवत्तपस्याभिरता दशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम्। तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसामुपादिशद्भक्ततमस्तवस्तवम् स्तवन् जपन्तस्तममि जलान्तरे भवन्तमासे विशतायुतौ समाः भवत्सुखास्वादरसादमिवीष्य मिष्वियान् बभूव कालो ध्रुववन्न शीघ्रतां तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयात नारद प्रदर्शितात्मा भवदात्मताययौ। कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागापतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसा तावदया चतापमपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरुन् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेभिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथा विदः त्वमीश वातालय नाथ पाहि मां। नमः पार्वतीपतये हर हर महादेव। नारायण अखिल गुरु भगवन् नमस्ते। Okay, Shamla ji, it was good, but some of the places, you know, the hraswa is becoming a dirgha. So just watch out. Then what happens is, then the next word, there's a little bit of a problem then. So, and the dvitva also, and I think 18 and 18, 19, you practice a bit more. Okay. Okay, but good. Okay, who's next? Lalita, you, isn't it? Are you doing 20? Who is next? Let me check. There's not much time, maybe. Lata, I would probably pause right now, yeah, because we don't want to miss the practice, the timing for the daily Gita. Yeah. I would probably stop now, 9 o'clock, right? I mean, it's but it's 9:15 only. It is there. We have another 15 minutes. So maybe last time someone didn't. Last time I wasn't there and someone didn't log off and they were waiting forever. So I would recommend just, I don't know who else is there to chant right now. There's Lalita, and after that it's Indira ji and then myself. Maybe we can have one more person and then stop. Or it's 9 o'clock already, we can stop. It's not yet 9, one more minute. Yeah. I mean, okay, I think, then. Yeah. So then tomorrow we are, I hope all of you will join because I think we can move on from there. Yeah, we start from this, whatever. Yeah, from tomorrow. Tomorrow we'll start from 22. Awesome. And if Nikhila joins, then it's from 20. I think Nikhila doesn't join because she has work. No, she made it. Yeah, okay, now never mind. Okay, so that's it. Perfect. If she does, great. So, I'm just saying, yeah, please start from whenever, wherever it's finished. Whoever joins, and yeah, please join tomorrow. Sorry, I won't be able to join. Yeah. And those of you who are still trying to get some feedback, you're welcome to post it in that practice group. Hopefully this weekend I'll be able to get to it. I know I told last week I couldn't, but this weekend I will be able to get to it if you want to post in the group. Yeah. Thank you, everyone. Okay. Thank you. Thank you for joining. Hari Om. Thank you. Hari Om. Hari Om. Thank you. Hari Om. Thank you, Lata ji. Hari Om. Hari Om. Thank you very much. Hari Om. Hari Om.